गोपिका जीवन स्मरणम गोविंदा गोविंदा पंच सप्ततितमं दशकम एलुपत्ति ऐंदावदु दशकत्तिले भगवान कंसन वदं पण्णिनद वर्णिक्करार प्रातसंत्रस्त भोज क्षितिपति वचसा प्रस्तुते मल्लतूर्ये संगे राज्ञां च मंचा नभि अयुषि गते नंदगोपेपि हर्म्यं कंसे सौदादिरूढे त्वमपि सह बलः सानुगच्चारुवेशो रंगद्वारं गतो भूः कुपितकुवलया पीडनागावलीडम् पापिष्टापेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदात् अधिकजवजुषा हस्तिना गृह्यमाणः केली मुक्तोत गोपी कुचकलशचिरस्पर्धिनं कुंभमस्य व्याहत्यालीयदास्त्वं चरणभुवि पुनः निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडन्नापात्य भूमौ पुनरभिपततः तस्य दन्तं सजीवम् मूलात् उन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितम् राधिकायै दिशेति गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गी रभसहृतमनो लोचना वीक्ष्य लोकाः हंहो धन्योऽनुनन्दो नहि नहि पशुपालाङ्गनानो यशोदा नो नो धन्ये क्षणाः स्म त्रिजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्द सान्द्रप्रकाशं गोपेषु त्वं विलासीः न खलु बहुजनैः तावदावेति तो भूः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौगाः पूर्णानन्दाविपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेते जटजटितिमितो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षणविविधरणान्यासतां तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुरगमदयम् भूरिशो बन्धमोक्षान् हादिकष्टं कुमारौ सललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीम् चाणूरं तं करोत् ब्राह्मणविगळदसुं पोतयामासितोर्व्यां पिष्टोऽभून्मुष्टिकोऽपि द्रुतमतहलिना नष्टशिष्टैर्ददावे कंसः संवार्य तूर्यं कलमतिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषत् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चन्नुदञ्चति खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनी सद्यो निष्पिष्टसन्धिं
भुवि नरपतिम् आपात्य तस्योपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरिपतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमः तदानीं सततमपि भिया त्वद्गतात्मा सबेजे सायुज्यं त्वद्वदोत्था परम परमियं वासना कालने मेहे तद्भ्रातृ नष्टपिष्ट्वा द्रुतमत पितरौ सन्नमन उग्रसेनं कृत्वा राजानं उच्चैः यदुकुलं अखिलं मोदयन् कामदानैः भक्तानाम् उत्तमं चोद्धवम् अमरगुरोः आप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्दिमे सर्वरोगान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा